श्रीसङ्कटास्तोत्रम् नारद उवाच जैगीषव्या मुनिश्रेष्ठा सर्वज्ञा सुखदायका आख्यानानि सुपुण्यानि श्रुतानि त्वत्प्रसादतः न तृप्तिमधिगच्छामि तव वाक्मृतेन च वदस्वैकां महाप्राज्ञा सङ्कटाख्यानामुत्तमाम् इति तस्या वच श्रुत्वा जैगीषव्ये ब्रवीदि वचः सङ्कटानाशनां स्तोत्रं शृणु देवर्षि सत्तमा द्वापरे च पुरावृत्ते भ्रष्टराज्यो युधिष्ठिरः भ्रातृभिः सहितोरन्ये निर्वेदां परमां मतः तदानीं तु ततः काशीं पुरीं गच्छान् महामुनिः मार्कण्डेय समायाता सह शिष्यैर्महायशः पूजितो धर्मराजेन प्राह हृष्टो महामुनिः कथां ते म्लानवदन मे तत्त्वं मां निवेदय युधिष्ठिर उवाच सङ्कटां मे महत्प्राप्ता मे तादृग्वदनं ततः एतन्निवारणोपायं किञ्चिद् ब्रूहि महामते मार्कण्डेय उवाच आनन्दकानने देवी सङ्कटानामाविश्रुता वीरेश्वरोत्तरे भागे चन्द्रेशस्या च पूर्वतः शृणु नामाष्टकां तस्या सर्वसिद्धिकरां नृणां सङ्कटा प्रथमं नाम द्वितीयां विजया तथा तृतीयां कामदा प्रोक्ता चतुर्थां दुःखहारिणी सर्वाणि पञ्चमं नाम षष्ठां कात्यायनी तथा सप्तमां भीमवदना सर्वरोगहराष्टकां नामाष्टकामिदां पुण्यां त्रिसन्ध्यां श्रद्धयान्वितः या पठेत् पाठयेद्वापि नरो मुच्येत सङ्कटात् इत्युक्त्वा द्विजश्रेष्ठ स्वयं वाराणसीं यजो तथा सम्पूज्य तां देवी वीरेश्वरा समान्वितां भुजैश्चादशभिर्युक्तां लोचनात्रयभूषितां मालाकमण्डलोपेतां पद्माशङ्खगदायुतां त्रिशूलचापडमरू खड्गाचर्मा विभूषितां वरदाभयहस्तां तां प्राणम्या विधिनन्दनः वरत्रयां गृहीत्वा तु ततो विष्णुपुरां यायो एतत् स्तोत्रस्य पठनं पुत्रपौत्रादिवर्धनं सङ्कटनाशनञ्चैव त्रिषु लोकेषु विश्रुतां गोपनीयां प्रयत्नेन महावन्ध्या प्रसूतिकृत् इति श्रीपद्मपुराणे श्रीसङ्कटस्तोत्रं सम्पूर्णम्।